बृहस्पतिः द्रवन्देन्द्रस्याग्निश्चराष्ट्रन्दारयतां ध्रुवम् ॐ धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात् ॐ ओषधे संबन्धे सोमेन दाराज्ञा यस्मे करोति ब्राह्मस्य गुणराजन् वारयामसे ॐ हिरण् डिलीट नहीं करो फिर नहीं लेना ओके ना ॐ ध्रुवाध्यो ध्रुवा पृथिवी ध्रुवं विश्वं मिदं जगतो ध्रुवाः पर्वता इमे ॐ हिरण्यरूपस हिरण्यसन्द्रगवान्नवाच्छेद हिरण्यवर्णः हिरण्ययात्तर्योनेर्षिद्ध्या हिरण्यदादद्यन्नमस्मै सहिरत्नानि दाशुषे सुवासविधापकः तं भागं चित्रमीमहे ओषधसंवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुन् राजन् वारयामदे आकृष्णेधा वर्तमानो निवेशं समर्तञ्च हिरण्येन सुधारदेन देवो याद्भो नान्व्यपस्यन् ॐ अग्निन्धोतं वृणीमहे होतारं विश्वेश आस्ये किं सुकृतम् ॐ पर्वदेवावजाजलः इन्द्रैवेह द्रवस्तिष्ठ इह राष्ट्रमुधारय अभिदिष्टप्रधन्यतः अधरे सन्तु शत्रवः इन्द्रैवाह वृत्रः तिष्ठ अपः क्षेत्राणि सञ्जयन् इन्द्रयेण वधेतरतो द्रवन् द्रवेण हविषा तस्मै देवादिभ्रवन् अयं च ब्रह्मणस्पतिः अयं मुहूर्तस्मुहूर्तोऽस्तु एतस्मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां अत्यंत अनुकूल्यता बलसिद्धिरस्तु ओम तदेव लग्नं तदनं तदेव धाराबलं चन्द्रबलं तदेवाः विद्याबलं दैवबलं तदेव लक्ष्मीपदेते गृहो स्मरामि ఏమండి ఆ కూష్మాండని కొట్టండి कूष्मांड देवता गच्छ कूष्मांडबलं मोक्ष्वा यजमानस्याः मां रक्षा आयकर्ता पुष्टिकर्ता दुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता ऐश्वर्यकर्ता आरोग्यकर्ता कल्याणकर्ता भवानेन कूष्मांड महाधने धनं मेषुदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं सश्वाजापि गोरधं प्रजानां भवतमादा आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रेयमेश्वरे ओम हिरण्यभात्रमधो भोर्णन्ताद्भ्योसानिधि एकधां ब्रह्मणपहरति एकदविजमानाय आयुस्तेजो दधाति मंगलनीराजन देवेंद्र शुद्धाचरण समर्पयामि नमस्करोमि नमस्कारान् समर्पयामि माता महाराज्ञी की जय जय
सर्वार्थ साधके शरण्ये त्रयंबके गौरी नारायणे नमोस्तुते वास्तो ओष्पदे प्रतिहान्यस्मान् च वेषो अनमेव भवानः यत्वेमहे प्रतिदन्नो जस्वन्न एतदेशुष्पदे. Please do subscribe to Telugu Rajyam channel. Please do subscribe to Telugu Rajyam channel. Please do subscribe to Telugu Rajyam channel. హాయ్ అండి, నేను మీ ఆర్పీని నెల్లూరు పెద్దారెడ్డి చేపల పులుసు ఓనర్ని. మీరు తెలుగు రాజ్యం అనే ఈ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని మంచి మంచి వీడియోలతో వస్తారు. థ్యాంక్ యూ సో మచ్. Hi people, I'm Sonakshi Verma and you please watch Telugu Rajyam and please subscribe to the channel.